श्रीमहाकालशनिमृत्युञ्जयस्तोत्रम्। ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालन्नुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। हर्तारं गृहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां। चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोऽभि स्थिरात्मा विद्युतयुतः। ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः। ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालन्नुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं
मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोभिः स्थिरात्मा विद्युतयुतः ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालन्नुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं
मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोभिस्थिरात्मा विद्युतयुतः ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालन्नुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोभिस्थिरात्मा विद्युतयुतः ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे
आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः। ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालन्नुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां। चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोभिः स्थिरात्मा विद्युतयुतः। ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे। आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः। ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालन्नुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां
दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं गृहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोभिः विद्युतयुतः ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः ॐ ह्रीं श्रीकालरूपीं नमस्तेस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालन्नुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं गृहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं
भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोऽभि स्थिरात्मा विद्युतयुतः ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः नमः कालशरीराय कालन्नुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोऽभि स्थिरात्मा विद्युतयुतः
ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः। ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालन्नुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं गृहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां। चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोभिः स्थिरात्मा विद्युतयुतः। ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः। ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालन्नुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं
नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं गृहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां। चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः। चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोऽभि स्थिरात्मा विद्युतयुतः। ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः। ॐ ह्रीं श्रीकालरूपीं नमस्तेऽस्तु सर्वपापप्रणाशकः त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालन्नुन्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानाम् अभयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं गृहजातानां फलानाम् अघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तिमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं
नमस्यामि शनैश्चरं दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कालस्य वशगाः सर्वे न कालः कस्यचित् वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवतां चण्डीशो रुद्रडाकिन्या क्रान्तः चण्डीश उच्यते विद्युदाकलितो नद्यां समारूढो रसाधिपः चण्डीशः शुकसंयुक्तो जिह्व्या ललितः पुनः क्षतजस्तामशीशोऽभि स्थिरात्मा विद्युतयुतः ॐ ह्रीं नमोऽन्तो मनुरित्येष शनितुष्टिकरः शिवे आद्यन्ते अष्टोत्तरशतं मनुमेकं जपेन्नरः इति श्रीमहाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्।